विचार सार परमा माध्यम जगत व्यापिनीं वेदा पुस्तक धारिणीं अवयदां जैत्यन्धकारापहां हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् या वन्द्यन्तुसरारधवला या सुवस्त्रामिता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करपरिवर्तिते वै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषषड्योद्भवा सरासतिमया दृष्टविनापुस्तकधारिणी हंसमानसंयुक्तविदधानं करोतु मे अखंड मंडलाकारं जपतेन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। गुरुः ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। हरे ओम आनुवग्राः ततवो जन्तु विस्मदो तदासो आतरेतासो उद्गजः देवानो यथा सदमुद्गृहे आसन्नप्रायोगोरक्षितारे दिवे दिवे देवानां भद्रस्वमतिर्वेजयतां देवानागोङ्गतिरयुनिवृत्ततां देवानागों स्वशमुपशे दिवाभयं देवान् आयुर्प्रतिरन्तो जीवस्य तान् कुर्वयानि वेदामये भयं भयं मित्रमदितिं दक्षमश्रिदम् अर्जननं वरुणभिं सोममश्विना सरस्वतिनः शुभगामयस्करत्ता तन्नो वातो मयो भुवातु हे भजन्तन्माता पृथिवी पिता जोः तद्ग्रावाणः सोमशतो मयो भयास्तदस्विना समृतं दृश्याचुवम् तमिसानं जलता प्रतिभा स्वतिं धियं जुन्नमसे मये भयम् सुखानुजथाभ्येदसामा सदनुदुर्दे रक्षिता प्रायुरब्धः स्वस्ति स्वस्ति न इन्द्रो वर्गसर्वाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति न परीक्षो अर्षनेमिः स्वस्ति न बृहस्पतिर्दधातु एकादशवामरुतः प्रसिन्नमातरः शिवं जापानो विदते भोजन्मया अभिजीवामनवः शूरचक्षसो विश्वेनो देवा अवशादमन्यः भद्रं कर्णेवे श्रीभूयामदेवा भद्रं पक्षेमाक्षभिर्जयात्राः स्थिरे रङ्गे तुष्टवादं शस्त्रनो हृदसे महीदेवहितं जदायुः सतमिन्दो सरदो अन्त्यदेवाजिप्राणसगराजरसन्तनुनां पुत्रासो चक्रपितरो भवन्ति मानो मज्जारे प्रतायुनन्तो कदितिर्गोरदिगेरन्तरिक्षमदितिर्माता शपुता शपुत्रा विश्वे देवा अदितिः पञ्च जना अदितिर्जातमदितिर्जनितं देवो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरुपदयः शान्तिर्वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्मशान्तिः सर्वगुं
शांति श्यामा शांति जतो यतः शनि हसे ततो नो अभयं पुरुषन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वेनि देव सवितुर्दुरितानि पराशुभ जन्मव्रतन्नाशुभ हरे ॐ गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधेनां त्वा निधिपतिं हवामहे पशूनाम् आहमजानि गृहपदमा त्वमजासि गृहपदं मा हरे ॐ अम्बे अम्बिकें बालिके नमानयतु काचन सशस्त्र स्वतः सुभद्रेकां प्रियवासिनीं मा ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु ॐ श्रीमन्गणाधिपते नमः ॐ उमामहेश्वराभ्यां नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ बालेहिरण्यगर्भाभ्यां नमः ॐ सजीवपुरन्दराभ्यां नमः ॐ माते गुरुदेव गुरुचरणगुरुदेभ्यो नमः ॐ विश्वगुरुताभ्यो नमः ॐ सिद्धिबुद्धिसहिताय गणाधिपतये नमः ॐ सुमुखस्यगदन्तस्तकपिलोदकलम्बोदरसुगुरोगन्नाशविनायक धूमकेतुगणादत्वालचन्द्रगदानः द्वादशोतानि नामानि य तथारम्भ विद्यारम्भध्यायते प्रदर्शे निगमे तथा संग्रामे संकटे चैव विनमितश्च न जायते शुक्लाम्बरधरं देवं शिशुहरणं च सर्वासुरासुरे सर्वविघ्नहस्तस्मै गणाधिपते नमः ॐ पुष्पे